शेभ्यः ऊर्ध्वं चिगातु भेषजं शन्नो वस्तु द्विपदेशं चतुष्पदे ॐ शान्तिः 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 हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद् स भूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यश्च भव्यं उतामृतत्वस्वेशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुच्छपूरुषः पादोश्चेह भवात् पुनः तथो विश्वं यक्रामतो तथो विश्वं यक्रामतो शासनानशनेयभिः तस्माज्जज्ञात् सर्वबीजान् न्यपब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्त्वा या सा पद्मासनस्तां विपुलकटितटी पद्मपत्रायताक्षि गम्भीरा वर्तनाभिस्तनभरतमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यपुष्टां करीशनीं ईश्वरेगुं सर्वभूतानां तामिवोपह्वये श्रियं श्रेर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसखा ममाकोतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्रेयतां यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धमां श्रियं वनस्पतिस्तव वृक्षोधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसगकीर्तिश्च मनिना सह प्रातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिपाशामलाञ्ज्येष्टा लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वार्णिर्नुद मे गृहात् गन्धां नित्यपुष्टां करीशनीम् ईश्वरेगुं सर्वभूतानां तामिवोपह्वये श्रियं श्रेर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसखा ममाकोतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्रेयतां यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धमां श्रियं सोऽस्मितां हिरण्यप्राकारा मार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिवोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे हिरण्यवर्णां हरिणीं सुवर्णरजितस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रेर्माधे प्रति दशरथस्रः त्वमेवं विद्वानमृतादिह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा